पाण्याने धुतल्या जात आहेत. वेदमंत्राच्या घोषासह आपण या सगळ्याचा आनंद घेणार आहोत, आस्वाद घेणार आहोत. यानंतर 91 दिव्यांनी पारंपरिक पद्धतीनं त्यांचं औक्षण करण्यात येईल, वस्त्र फुलांची परडी त्यांना देण्यात येईल आणि वेदमंत्राच्या घोषणांना सुरुवात करत. ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम्। ॐ स्वस्ति नो मिमेदामश्विना भगः स्वस्ति देव्यदेतिरनर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायमुपब्रवामहै सोमो स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणो स्वस्तये स्वस्तय आदित्यासो भवन्तु नः। विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसु रग्ने स्वस्तये देवा अवन्त्वभव स्वस्तये स्वस्ति नो रुद्रपात्वं हसः स्वस्ति मित्रावरुणा।